अथ द्वितीयोऽध्यायः। सूत उवाच अगस्त्यमुनिरित्युक्त्वा चक्रतीर्थाश्रयां कथां विभोर्विष्णुहरेश्चापि पुनराह द्विजोत्तमाः। अगस्त्य उवाच पुरा ब्रह्मा जगत्स्रष्टा विज्ञाय हरिमच्युतम् अयोध्यावासिनं देवं तत्र चक्रे स्थितिं स्वयम् आगत्य कृतवान् तत्र यात्रां ब्रह्मा यथाविधि यज्ञं वै विधिवच्चक्रे नानासंभारसंयुतं ततः स कृतवांस्तत्र ब्रह्मा लोकपितामहः कुण्डं स्वनाम्ना विपुलं नानादेवसमन्वितम् विस्तीर्णजलकल्लोल कलितं कलुषापहं कुमुदोत्पलकल्हार पुण्डरीककुलाकुलं हंससारसचक्राह्व विहङ्गममनोहरम् तटान्तविटपोल्लासी पत्रत्रिगुणसङ्कुलम् तत्र कुण्डे सुराः सर्वे स्नाता शुद्धिसमन्विताः बभूवुरद्धा विगतरजस्का विमलत्विषः तदाश्चर्यं महद्दृष्ट्वा ते सर्वे सहसासुराः ब्रह्माणं प्रणिपत्योचुः भक्त्या प्राञ्जलयस्तदा देवावूचुः भगवन् ब्रूहि तत्त्वेन माहात्म्यं कमलासन अस्य कुण्डस्य सकलं खातस्य विमलत्विषः अत्र स्नानेन सर्वेषाम् अस्माकं विगतं रजः महदाश्चर्यमेतस्य दृष्ट्वा कुण्डस्य विस्मिताः सर्वे वयं सुरश्रेष्ठ कृपया त्वमतो वद। ब्रह्मोवाच शृण्वन्तु सर्वे त्रिदशाः सावधानाः सविस्मयाः कुण्डस्यैतस्य माहात्म्यं नानाफलसमन्वितम् अत्र स्नानेन विधिवत् पापात्मानोऽपि जन्तवः विमानं हंससंयुक्ताम् आस्थाय रुचिराम्बराः निवसन्ति ब्रह्मलोके यावदाभूतसम्प्लवम् अत्र दानेन होमेन यथाशक्त्या सुरोत्तमाः तुलाश्वमेधयोः पुण्यं प्राप्नुयुर्मुनिसत्तम ममास्मिन् सरसि श्रीमान् जायते स्नानतो नरः तस्मादत्र विधानेन स्नानं दानं जपादिकं सर्वयज्ञसमं स्याद्वै महापातकनाशनम् ब्रह्मकुण्डमिति ख्यातम् इतो यास्यत्यनुत्तमाम् अस्मिन् कुण्डे च सान्निध्यं भविष्यति सदा मम कार्तिके शुक्लपक्षस्य चतुर्दश्यां सुरोत्तमाः यात्रा भविष्यति सदा सुरा संवत्सरी मम शुभप्रदा महापापराशिनाशकरी तदा स्वर्णं चैव सदा देयं वासांसि विविधानि च निजशक्त्या प्रकर्तव्या सुरास्तृप्तिर्द्विजन्मनाम्। अगस्त्य उवाच इत्युक्त्वा देवदेवोऽयं ब्रह्मा लोकपितामहः अन्तर्दधे सुरैः सार्धं तीर्थं दृष्ट्वा तपोधन तदा प्रभृति तत्कुण्डं विख्यातं परमं भुवि
चक्रतीर्थाच्च पूर्वस्यां दिशि कुण्डं स्थितं महत्। सूत उवाच इत्युक्त्वा स तपोराशिः अगस्त्यः कुम्भसम्भवः पुनः पृष्टो मुनिवरो व्यासायावीवदत्कथाम्। अगस्त्य उवाच अन्यत् शृणु महाभाग तीर्थं दुष्कृति दुर्लभम् ऋणमोचन संज्ञं तु सरयूतीरसंगमम्। ब्रह्मकुण्डान् मुनिवर धनुः सप्तशतेन च पूर्वोत्तर दिशा भागे संस्थितं सरयूजले। तत्र पूर्वं मुनिवरो लोमशो नामतः तीर्थयात्रा प्रसंगेन स्नानं चक्रे विधानतः। ततः स ऋणनिर्मुक्तो बभूव गतकल्मषः तदाश्चर्यं महद्दृष्ट्वा मुनीन् सानन्दमब्रवीत्। पश्यन्त्वेतस्य महतो गुणांस्तीर्थवरस्य वै भुजादूर्ध्वं तथा कृत्वा हर्षेणाश्रुलोचनः। लोमश उवाच ऋणमोचन संज्ञं तु तीर्थमेतदनुत्तमम् यत्र स्नानेन जन्तूनां ऋणनिर्यातनं भवेत्। ऐहिकं पारलौकिक्यं यद्धृणत्रितयं नृणां तत्सर्वं स्नानमात्रेण तीर्थेऽस्मिन् नश्यति क्षणात्। सर्वतीर्थोत्तमं चैतत् सद्यः प्रत्ययकारकम् मया चास्य फलं सम्यग् अनुभूतं ऋणादिह। तस्मादत्र विधानेन स्नानं दानं च शक्तितः कर्तव्यं श्रद्धया युक्तैः सर्वदा फलकाङ्क्षिभिः। स्नातव्यं च सुवर्णं च देयं वस्त्रादिशक्तितः। अगस्त्य उवाच इत्युक्त्वा तीर्थमाहात्म्यं लोमशो मुनिसत्तमः अन्तर्दधे मुनिश्रेष्ठः स्तुवन् तीर्थगुणान् मुदा। इत्येतत् कथितं विप्र ऋणमोचनसंज्ञकम् यत्र स्नानेन जन्तूनां ऋणं नश्यति तत्क्षणात्। ऋणमोक्षणतीर्थं तु पूर्वतः सरयूजले धनुर्द्विषत्यातीर्थं च पापमोचनसंज्ञकम्। सर्वपापविशुद्धात्मा तत्र स्नानेन मानवः जायते तत्क्षणादेव नात्र कार्या विचारणा। मया तत्र मुनिश्रेष्ठ दृष्टं माहात्म्यमुत्तमम् पाञ्चालदेशसम्भूतो नाम्ना नरहरिर्द्विजः। असत्सङ्गप्रभावेन पापात्मा समजायत नानाविधानि पापानि ब्रह्महत्यादिकानि च कृतवान् पापि संगेन त्रयीमार्गविनिन्दकः स कदाचित् साधुसङ्गात् तीर्थयात्रा प्रसङ्गतः। अयोध्यामागतो विप्र महापातककृद्विजः पापमोचनतीर्थे तु स्नातः सत्सङ्गतो द्विजः पापराशि विनष्टोऽस्य निष्पापः समभूत् क्षणात्। दिवः पपात तन्मूर्ध्नि पुष्पवृष्टिर्मुनीश्वर दिव्यं विमानमारुह्य विष्णुलोके गतो द्विजः। तद्दृष्ट्वा महदाश्चर्यं मया च द्विजपुङ्गव श्रद्धया परया तत्र कृतं स्नानं विशेषतः।
माघकृष्णचतुर्दश्यां तत्र स्नानं विशेषतः दानं च मनुजैः कार्यं सर्वपापविशुद्धये अन्यदा तु कृते स्नाने सर्वपापक्षयो भवेत् पापमोचनतीर्थे तु पूर्वं तु सरयूजले धनुःशतप्रमाणेन वर्तते तीर्थमुत्तमम् सहस्रधारासंज्ञं तु सर्वकिल्बिषनाशनम् यस्मिन् रामाज्ञया वीरो लक्ष्मणः परवीरः प्राणानुत्सृज्य योगेन ययौ शेषात्मतां पुरा सार्धहस्तत्रयेणैव प्रमाणं धनुषो विदुः चतुर्भिर्हस्तकैः संख्या दण्ड इत्यभिधीयते। सूत उवाच इत्थं तदा समाकर्ण्य कुम्भयोनिमुनेस्तदा कृष्णद्वैपायनो व्यासः पुनः पप्रच्छ कौतुकात्। व्यास उवाच सहस्रधारा माहात्म्यं विस्तराद्वद सुव्रत शृण्वन्स्तीर्थस्य माहात्म्यं न तृप्यति मनो मम। अगस्त्य उवाच सावधान शृणु मुने कथां कथयतो मम सहस्रधारातीर्थस्य समुत्पत्तिं महोदयात्। पुरा रामो रघुपतिः देवकार्यं विधाय वै कालेन सह संगम्य मन्त्रं चक्रे नरेश्वरः। आवां मन्त्रयमाणौ हि यः पश्येत् अन्तिकागतः मया त्याज्यो भवेत् क्षिप्रम् इत्थं चक्रे च संविदम्। तस्मिन् मन्त्रयमाणे हि द्वारे तिष्ठति लक्ष्मणे आगतः स तपो राशिः दुर्वासाः तेजसां निधिः। आगत्य लक्ष्मणं शीघ्रं प्रत्योवाच क्षुधाकुलः। दुर्वासा उवाच सौमित्रे गच्छ शीघ्रं त्वं रामाग्रे मां निवेदय कार्यार्थिनमिदं वाक्यं नान्यथा कर्तुमर्हसि। अगस्त्य उवाच शापाद्भीतः स सौमित्रिः द्रुतं गत्वा तयोः पुरः मुनिं निवेदयामास रामाग्रे दर्शनार्थिनं दुर्वाससं तपोराशिम् अत्रिनन्दनमागतम्। रामोऽपि कालमामन्त्र्य प्रस्थाप्य च बहिर्ययौ दृष्ट्वा मुनिं तं प्रणतः सम्भोज्य प्रभुरादरात्। दुर्वाससं मुनिवरं प्रस्थाप्य स्वयमादरात् सत्यभङ्गभयाद्वीरो लक्ष्मणं त्यक्तवांस्तदा। लक्ष्मणोऽपि तदा वीरः कुर्वन् अवितथं वचः भ्रातुर्ज्येष्ठस्य सुमतिः सरयूतीरमाययौ तत्र गत्वा च स्नात्वा ध्यानमास्थाय सत्वरं चिदात्मनि मनःशान्तं संगम्यावस्थितस्तथा। ततः प्रादुरभूत् तत्र सहस्रपणमण्डितः शेषश्चक्षुश्रवाः श्रेष्ठः क्षितिं भित्त्वा सहस्रधा। सुरलोकात् सुरेन्द्रोऽपि समागादमरैः सह ततः शेषात्मतां यातं लक्ष्मणं सत्यसङ्गरम्। उवाच मधुरं शक्रः
सुराणां तत्र पश्यताम्। इन्द्र उवाच लक्ष्मणोत्तिष्ठ शीघ्रं त्वम् आरोहस्व पदं स्वकम् देवकार्यं कृतं वीर त्वया रिपुनिषूदन। वैष्णवं परमं स्थानं प्राप्नुहि त्वं सनातनं भवन्मूर्तिः समायातः शेषोऽपि विलसत्फणः। सहस्रधा क्षितिं भित्त्वा सहस्रपणमण्डलैः क्षिते सहस्रच्छिद्रेषु यस्माद्भित्त्वा समुद्गताः फणसाहस्रमणिभिः दग्धाः शेषस्य सुव्रत। तस्मादेतन्महातीर्थं सरयूतीरगं शुभं ख्यातं सहस्रधारेति भविष्यति न संशयः। एतत्क्षेत्रप्रमाणं तु धनुषां 25 अत्र स्नानेन दानेन श्राद्धेन श्रद्धयान्वितः सर्वपापविशुद्धात्मा विष्णुलोकं व्रजेन्नरः। अत्र स्नातो नरो धीमान् शेषं सम्पूज्य चाव्ययम् तीर्थं सम्पूज्य विधिवत् विष्णुलोकमवाप्नुयात्। तस्मादत्र प्रकर्तव्यं स्नानं विधिपुरस्सरम्। शेषरूपा हि वध्येया पूज्या विप्रा विशेषतः। स्वर्णं चान्नं च वासांसि देयानि श्रद्धयान्वितैः। स्नानं दानं हरेः पूजा सर्वमक्षयतां व्रजेते। तस्मादेतन्महातीर्थं सर्वकामफलप्रदं क्षितौ भविष्यति सदा नात्र कार्या विचारणा। श्रावणे शुक्लपक्षस्य या तिथिः पंचमी भवेत् तस्यामत्र प्रकर्तव्यो नागानुद्दिश्य यत्नतः। उत्सवो विपुलः सद्भिः शेषपूजा पुरस्सरम्। उत्सवे तु कृते तत्र तीर्थे महति मानवैः सन्तोष्य च द्विजान् भक्त्या नागपूजा पुरस्सरम्। सन्तुष्टाः फणिनः सर्वे पीडयन्ति न मानुषान्। वैशाखमासे ये स्नानं कुर्वन्त्यत्र समाहिताः न तेषां पुनरावृत्तिः कल्पकोटिशतैरपि। तस्मादत्र प्रकर्तव्यं माधवे यत्नतो नरैः। स्नानं दानं हरिः पूज्यो ब्राह्मणाश्च विशेषतः। तीर्थे कृतेऽत्र मनुजैः सर्वकामफलप्रदः। विष्णुमुद्दिश्य यो दद्यात् सालंकारां पयस्विनीं सवत्साम् अत्र यत्तीर्थे सत्पात्राय द्विजन्मने। तस्य वासो भवेन्नित्यं विष्णुलोके सनातने। अक्षय्यं स्वर्गमाप्नोति तीर्थस्नानेन मानवः। अत्र पूज्यौ विशेषेण नरैः श्रद्धासमन्वितैः। वैशाखे मास्यलङ्कारैः वस्त्रैश्च विजदम्पती। लक्ष्मीनारायणप्रीत्यै लक्ष्मीप्राप्त्यै विशेषतः। वैशाखे मासि तीर्थानि पृथिवी संस्थितानि वै। सर्वाण्यपि च संगत्य स्थास्यन्त्यत्र न संशयः। तस्मादत्र विशेषेण वैशाखे स्नानतो नृणां सर्वतीर्थावगाहस्य भविष्यति फलं महत्। अगस्त्य उवाच इत्युक्त्वा मुनिराजेन्द्रो लक्ष्मणं सुरसङ्गतं शेषं संस्थाप्य तत्तीर्थे भूभारहरणक्षमं। लक्ष्मणं यानमारोप्य प्रतस्थे दिवमादरात्। तदा प्रभृति तत्तीर्थं
विख्यातिं परमां ययौ वैशाखे मासि तीर्थस्य माहात्म्यं परमं स्मृतं पंचम्यामपि शुक्लायां श्रावणस्य विशेषतः अन्यदा पर्वणि श्रेष्ठं विशेषं स्नानमाचरेत् सहस्रधारा तीर्थे च नरः स्वर्गमवाप्नुयात् विधिवदिह हि धीमान् स्नानदानानि तीर्थे नरवर इह शक्त्या यः करोत्यादरेण स इह विपुलभोगान् निर्मलात्मा च भक्त्या भजति भुजगशायि श्रीपतेरात्मनैक्यम् इति श्रीस्कान्दे महापुराणे एकादशी इति साहस्र्यां संहितायां द्वितीये वैष्णवखण्डे अयोध्यामाहात्म्ये ब्रह्मकुण्ड सहस्रधारातीर्थमाहात्म्यवर्णनं नाम द्वितीयोऽध्यायः।